ॐ श्री गणेशाय नमः। अथ श्री नवग्रह कवचम्। ॐ शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च तिथियोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशि सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः। ॐ शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च तिथियोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशि सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः। ॐ शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च तिथियोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशि सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः। ॐ शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च तिथियोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंसौ राशि सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहराम्। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत्। बहुवपत्या जीववत्सा कवचस्य प्रसादतः। ॐ शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कणथस्य शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मेदितिनन्दनः। पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च। तिथियोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंसौ राशि सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहराम्। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत्। बहुवपत्या जीववत्सा कवचस्य प्रसादतः। ॐ शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कणथस्य शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मेदितिनन्दनः। पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च। तिथियोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंसौ राशि सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहराम्। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत्। बहुवपत्या जीववत्सा कवचस्य प्रसादतः। ॐ शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कणथस्य शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मेदितिनन्दनः। पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च। तिथियोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंसौ राशि सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहराम्। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत्। बहुवपत्या जीववत्सा कवचस्य प्रसादतः। इति गृहयामले उत्तरखण्डे श्रीनवग्रह कवचं सम्पूर्णम्।